नमः वामनाय नमः श्रीधराय नमः श्रीकृष्णाय नमः पद्मनाभाय नमः दामोदराय नमः संघर्षाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः दक्षाय नमः नरसिंहाय नमः अच्युताय नमः धनार्दनाय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः రెండు అక్షంతలు తీసుకొని వాసన చేసి వెనక్కేసుకోండి రైట్ సైడ్ ओम तस्य वितुरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् शोभने अभ्युदय मुहूर्ते महाशिराग्ने आद्य ब्रह्मणः विधिवरन्ति शिवतवराह कल्पे वैवस्वतमन्त्रे कलियुगे प्रणवपादे जम्बूद्वीपे भरतवर्षे वर्तकण्डे मेरोः दक्षिण दिग्भागदेशे शीर्षेण प्रदेशे कृष्णागागर्यः मध्यप्रदेशे समस्त देवता ब्राह्मण गुरुचरसन्निधौ वसति सुगृहौ अस्मिन् वर्तमाने व्यावहारिक त्वया दुष्टचित्रभवति देवी त्वया ब्रह्मा गतश्रीरुतत्वया त्वया दुष्टचित्रं विन्ददेव सुसानो दिशस्वद्रविणो न मेधे मेधां मयीन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विना उपावा